श्री व्यंकटेश स्तोत्र। व्यंकटेशो वासुदेवः प्रद्युम्नो मितविक्रमः संकर्षणो निरुद्धश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनामो वेङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिः कृष्णः केशवो गरुडध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधरः पुण्डरीकाक्षः सर्वदेव स्तुतो हरिः श्रीनृसिंह महासिंह सूत्रकारः पुरातनः रमानाथो महाभरतात् मधुरः पुरुषोत्तमः चोलपुत्रप्रियः शान्तो ब्रह्मदिनं वरप्रदः श्रीनिधिः सर्वभूतानां भयकृद्भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावासः श्रीनिवासः श्रियः पतिः अच्युतानन्तगोविन्दो विष्णुर्वेङ्कटनायकः सर्वदैवैकशरणं सर्वदैवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः व्यङ्कटेशो वासुदेवः प्रद्युम्नो मितविक्रमः संकर्षणो निरुद्धश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनामो वेङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिः कृष्णः केशवो गरुडध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधरः पुण्डरीकाक्षः सर्वदेव स्तुतो हरिः श्रीनृसिंह महासिंह सूत्रकारः पुरातनः रमानाथो महाभरतात् मधुरः पुरुषोत्तमः चोलपुत्रप्रियः शान्तो ब्रह्मदिनं वरप्रदः श्रीनिधिः सर्वभूतानां भयकृद्भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावासः श्रीनिवासः श्रियः पतिः अच्युतानन्तगोविन्दो विष्णुर्वेङ्कटनायकः सर्वदैवैकशरणं सर्वदैवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः व्यङ्कटेशो वासुदेवः प्रद्युम्नो मितविक्रमः संकर्षणो निरुद्धश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनामो वेङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिः कृष्णः केशवो गरुडध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधरः पुण्डरीकाक्षः सर्वदेव स्तुतो हरिः श्रीनृसिंह महासिंह सूत्रकारः पुरातनः रमानाथो महाभरतात् मधुरः पुरुषोत्तमः चोलपुत्रप्रियः शान्तो ब्रह्मदिनं वरप्रदः श्रीनिधिः सर्वभूतानां भयकृद्भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावासः श्रीनिवासः श्रियः पतिः अच्युतानन्तगोविन्दो विष्णुर्वेङ्कटनायकः सर्वदैवैकशरणं सर्वदैवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः व्यङ्कटेशो वासुदेवः प्रद्युम्नो मितविक्रमः संकर्षणो निरुद्धश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनामो वेङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिः कृष्णः केशवो गरुडध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधरः पुण्डरीकाक्षः सर्वदेव स्तुतो हरिः श्रीनृसिंह महासिंह सूत्रकारः पुरातनः रमानाथो महाभरतात् मधुरः पुरुषोत्तमः चोलपुत्रप्रियः शान्तो ब्रह्मदिनं वरप्रदः श्रीनिधिः सर्वभूतानां भयकृद्भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावासः श्रीनिवासः श्रियः पतिः अच्युतानन्तगोविन्दो विष्णुर्वेङ्कटनायकः सर्वदैवैकशरणं सर्वदैवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः व्यङ्कटेशो वासुदेवः प्रद्युम्नो मितविक्रमः
सङ्कर्षणो निरुद्धश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनामो वेङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिः कृष्णः केशवो गरुडध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधरः पुण्डरीकाक्षः सर्वदेवस्तुतो हरिः श्रीनृसिंह महासिंह सूत्रकारः पुरातनः रमानाथो महाभरतात् मधुरः पुरुषोत्तमः चोलपुत्रप्रियः शान्तो ब्रह्मदिनं वरप्रदः श्रीनिधिः सर्वभूतानां भयकृद्भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावासः श्रीनिवासः श्रियः पतिः अच्युतानन्तगोविन्दो विष्णुर्वेङ्कटनायकः सर्वदैवैकशरणं सर्वदैवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः वेङ्कटेशो वासुदेवः प्रद्युम्नो मितविक्रमः सङ्कर्षणो निरुद्धश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनामो वेङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिः कृष्णः केशवो गरुडध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधरः पुण्डरीकाक्षः सर्वदेवस्तुतो हरिः श्रीनृसिंह महासिंह सूत्रकारः पुरातनः रमानाथो महाभरतात् मधुरः पुरुषोत्तमः चोलपुत्रप्रियः शान्तो ब्रह्मदिनं वरप्रदः श्रीनिधिः सर्वभूतानां भयकृद्भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावासः श्रीनिवासः श्रियः पतिः अच्युतानन्तगोविन्दो विष्णुर्वेङ्कटनायकः सर्वदैवैकशरणं सर्वदैवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः वेङ्कटेशो वासुदेवः प्रद्युम्नो मितविक्रमः सङ्कर्षणो निरुद्धश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनामो वेङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिः कृष्णः केशवो गरुडध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधरः पुण्डरीकाक्षः सर्वदेवस्तुतो हरिः श्रीनृसिंह महासिंह सूत्रकारः पुरातनः रमानाथो महाभरतात् मधुरः पुरुषोत्तमः चोलपुत्रप्रियः शान्तो ब्रह्मदिनं वरप्रदः श्रीनिधिः सर्वभूतानां भयकृद्भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावासः श्रीनिवासः श्रियः पतिः अच्युतानन्तगोविन्दो विष्णुर्वेङ्कटनायकः सर्वदैवैकशरणं सर्वदैवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः वेङ्कटेशो वासुदेवः प्रद्युम्नो मितविक्रमः सङ्कर्षणो निरुद्धश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनामो वेङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिः कृष्णः केशवो गरुडध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधरः पुण्डरीकाक्षः सर्वदेवस्तुतो हरिः श्रीनृसिंह महासिंह सूत्रकारः पुरातनः रमानाथो महाभरतात् मधुरः पुरुषोत्तमः चोलपुत्रप्रियः शान्तो ब्रह्मदिनं वरप्रदः श्रीनिधिः सर्वभूतानां भयकृद्भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावासः श्रीनिवासः श्रियः पतिः अच्युतानन्तगोविन्दो विष्णुर्वेङ्कटनायकः सर्वदैवैकशरणं सर्वदैवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः वेङ्कटेशो वासुदेवः प्रद्युम्नो मितविक्रमः सङ्कर्षणो निरुद्धश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनामो वेङ्कटाचलवासिनः
सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिः कृष्णः केशवो गरुडध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधरः पुण्डरीकाक्षः सर्वदेवस्तुतो हरिः श्रीनृसिंह महासिंह सूत्रकारः पुरातनः रमानाथो महाभरतात् मधुरः पुरुषोत्तमः चोलपुत्रप्रियः शान्तो ब्रह्मदिनं वरप्रदः श्रीनिधिः सर्वभूतानां भयकृद्भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावासः श्रीनिवासः श्रियः पतिः अच्युतानन्तगोविन्दो विष्णुर्वेङ्कटनायकः सर्वदैवेकशरणं सर्वदैवेकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः वेङ्कटेशो वासुदेवः प्रद्युम्नो मितविक्रमः सङ्कर्षणो निरुधश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनामो वेङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिः कृष्णः केशवो गरुडध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधरः पुण्डरीकाक्षः सर्वदेवस्तुतो हरिः श्रीनृसिंह महासिंह सूत्रकारः पुरातनः रमानाथो महाभरतात् मधुरः पुरुषोत्तमः चोलपुत्रप्रियः शान्तो ब्रह्मदिनं वरप्रदः श्रीनिधिः सर्वभूतानां भयकृद्भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावासः श्रीनिवासः श्रियः पतिः अच्युतानन्तगोविन्दो विष्णुर्वेङ्कटनायकः सर्वदैवेकशरणं सर्वदैवेकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः वेङ्कटेशो वासुदेवः प्रद्युम्नो मितविक्रमः सङ्कर्षणो निरुधश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनामो वेङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिः कृष्णः केशवो गरुडध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधरः पुण्डरीकाक्षः सर्वदेवस्तुतो हरिः श्रीनृसिंह महासिंह सूत्रकारः पुरातनः रमानाथो महाभरतात् मधुरः पुरुषोत्तमः चोलपुत्रप्रियः शान्तो ब्रह्मदिनं वरप्रदः श्रीनिधिः सर्वभूतानां भयकृद्भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावासः श्रीनिवासः श्रियः पतिः अच्युतानन्तगोविन्दो विष्णुर्वेङ्कटनायकः सर्वदैवेकशरणं सर्वदैवेकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः वेङ्कटेशो वासुदेवः प्रद्युम्नो मितविक्रमः सङ्कर्षणो निरुधश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनामो वेङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिः कृष्णः केशवो गरुडध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधरः पुण्डरीकाक्षः सर्वदेवस्तुतो हरिः श्रीनृसिंह महासिंह सूत्रकारः पुरातनः रमानाथो महाभरतात् मधुरः पुरुषोत्तमः चोलपुत्रप्रियः शान्तो ब्रह्मदिनं वरप्रदः श्रीनिधिः सर्वभूतानां भयकृद्भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावासः श्रीनिवासः श्रियः पतिः अच्युतानन्तगोविन्दो विष्णुर्वेङ्कटनायकः सर्वदैवेकशरणं सर्वदैवेकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः वेङ्कटेशो वासुदेवः प्रद्युम्नो मितविक्रमः सङ्कर्षणो निरुधश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनामो वेङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिः कृष्णः केशवो गरुडध्वजः
वराहो वामनश्चैव नारायण अधोक्षजः श्रीधरः पुण्डरीकाक्षः सर्वदेवस्तुतो हरिः श्रीनृसिंह महासिंह सूत्रकारः पुरातनः रमानाथो महाभरतात् मधुरः पुरुषोत्तमः चोलपुत्रप्रियः शान्तो ब्रह्मदिनं वरप्रदः श्रीनिधिः सर्वभूतानां भयकृद्भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावासः श्रीनिवासः श्रियः पतिः अच्युतानन्तगोविन्दो विष्णुर्वेङ्कटनायकः सर्वदैवेकशरणं सर्वदैवेकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः वेङ्कटेशो वासुदेवः प्रद्युम्नो मितविक्रमः सङ्कर्षणो निरुधश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनामो वेङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिः कृष्णः केशवो गरुडध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधरः पुण्डरीकाक्षः सर्वदेवस्तुतो हरिः श्रीनृसिंह महासिंह सूत्रकारः पुरातनः रमानाथो महाभरतात् मधुरः पुरुषोत्तमः चोलपुत्रप्रियः शान्तो ब्रह्मदिनं वरप्रदः श्रीनिधिः सर्वभूतानां भयकृद्भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावासः श्रीनिवासः श्रियः पतिः अच्युतानन्तगोविन्दो विष्णुर्वेङ्कटनायकः सर्वदैवेकशरणं सर्वदैवेकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः वेङ्कटेशो वासुदेवः प्रद्युम्नो मितविक्रमः सङ्कर्षणो निरुधश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनामो वेङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिः कृष्णः केशवो गरुडध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधरः पुण्डरीकाक्षः सर्वदेवस्तुतो हरिः श्रीनृसिंह महासिंह सूत्रकारः पुरातनः रमानाथो महाभरतात् मधुरः पुरुषोत्तमः चोलपुत्रप्रियः शान्तो ब्रह्मदिनं वरप्रदः श्रीनिधिः सर्वभूतानां भयकृद्भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावासः श्रीनिवासः श्रियः पतिः अच्युतानन्तगोविन्दो विष्णुर्वेङ्कटनायकः सर्वदैवेकशरणं सर्वदैवेकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः वेङ्कटेशो वासुदेवः प्रद्युम्नो मितविक्रमः सङ्कर्षणो निरुधश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनामो वेङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिः कृष्णः केशवो गरुडध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधरः पुण्डरीकाक्षः सर्वदेवस्तुतो हरिः श्रीनृसिंह महासिंह सूत्रकारः पुरातनः रमानाथो महाभरतात् मधुरः पुरुषोत्तमः चोलपुत्रप्रियः शान्तो ब्रह्मदिनं वरप्रदः श्रीनिधिः सर्वभूतानां भयकृद्भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावासः श्रीनिवासः श्रियः पतिः अच्युतानन्तगोविन्दो विष्णुर्वेङ्कटनायकः सर्वदैवेकशरणं सर्वदैवेकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः इतीदं कीर्तितं यस्य विष्णोरमिततेजसः त्रिकालयः पठे नित्यं पापं तस्य न विद्यते राजद्वारे पठेद घोरे सङ्ग्रामे रिपुसङ्कटे भूतसर्पपिशाचादि भयं नास्ति कदाचन अपुत्रो लभते पुत्रान् निर्धनो धनवाप्नवेत् रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् यदधिष्ठतमं लोके तत्तत् प्राप्नोत्य संशयः
ऐश्वर्यं राजसन्मानं भुक्ते मुक्ते फलप्रदं विष्णोर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्व ऐश्वर्यप्रदं नृणां सर्वमङ्गलकारकं मायाविपरमानन्द त्यक्त्वा वैकुण्ठमुत्तमं स्वामी पुष्करिणी तीरे रमया सह मोदते कल्याणाद्भूतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः. श्रीकृष्णार्पणमस्तु.